ओम गोदावरी नमः, भक्तवदनाय नमः, सर्वदासुने नमः, बोधवासाय नमः, बोधाभिष्ठाय नमः, कलादिताय नमः, कलाय नमः, कालकालाय नमः, कालतत्त्वनाय नमः, मृत्युंजयाय नमः, मृत्युअवतराय नमः, जीवधराय नमः, सर्वधराय नमः, भक्तसमर्थाय नमः, भक्तानुप्रयुक्ताय नमः, अन्नवस्त्राय नमः, आरोग्यक्षेमदाय नमः, धनमङ्गलविद्यालय नमः, बुद्धिसिद्धिदाय नमः, पुत्रमित्रकल्पबन्धुवाय नमः, योगक्षेममयाय नमः, आपद्बान्धवाय नमः, मार्गबन्धवे नमः, मुक्तिमुक्तसर्वभुवनाय नमः, प्रियाय नमः, प्रियवर्धनाय नमः, अन्तर्याय नमः, सुचिदात्मने नमः, नित्यनन्दनाय नमः, परमसुखदाय नमः, परमेश्वराय नमः, ध्यानस्वरूपिणे नमः, जगत्प्रदे नमः, भक्तानां नमः, भक्तवदाय नमः, भक्तभाजने नमः, भक्तानुग्रहाय नमः, शरणागतवत्सलाय नमः, भक्तिशक्तिपदाकाय नमः, ज्ञानवैराग्याय नमः, प्रेमपदाकाय नमः, संशयदापदुर्बल्याय नमः, गोवर्धनगन्धिर्भाय नमः, सर्वध्वंसने नमः, शुद्धसत्त्वसिताय नमः, गुणनिधिकाय नमः, अनन्तकालगुहाय नमः, अमितपराक्रमाय नमः, जैने नमः, दुर्दुष्टगोप्याय नमः, अपराजिताय नमः, दुर्लभ्यसुभगाय नमः, आशक्ष्याभिधाय नमः, सुरशक्तिमूर्तये नमः, सुरपसुन्दराय नमः, सुलोचाराय नमः, महारूपविश्वमूर्तये नमः, अरुवक्त्राय नमः, चिन्त्याय नमः, सूक्ष्माय नमः, सर्वन्तर्यामिने नमः, ॐ मनोवाग्देवताय नमः, प्रेममूर्तये नमः, सुलभदुर्बलाय नमः, असहाय सहायाय नमः, अनन्तनाथये नमः, सर्वपादपुत्रे नमः, अकर्मणेकर्ताय नमः, पुण्यश्लोककीर्तनाय नमः, तीर्थाय नमः, वासुदेवाय नमः, सुरंगते नमः, तत्त्वधारणे नमः, लोकनाथाय नमः, पवनाकाय नमः, अमृतांशवे नमः, भास्करप्रभाय नमः, ब्रह्मचरिणे नमः, सिद्धसर्वग्रामाय नमः, सिद्धेश्वराय नमः, सिद्धसङ्कल्पाय नमः, योगेश्वराय नमः, भगवतीये नमः, भक्तवश्याय नमः, सत्पुरुषाय नमः, पुरुषोत्तमाय नमः, चतुर्थबोधकाय नमः, कामादेशदवैरवसुन्दरे नमः, सर्वन्तसुमने नमः, श्री दक्षिणामूर्तये नमः, श्री वेङ्कटेश्वरणाय नमः, ॐ मधुरान्तचार्याय नमः, प्रपन्नासनाय नमः, संसारदुःखदुःखाराय नमः, सर्वभक्ताय नमः, सर्वमङ्गलकराय नमः, सर्वविश्वदाय नमः, स्वधाय नमः, सच्चिदानन्दरूपाय नमः, समस्तसद्गुरुसाईनाथाय नमः, ॐ श्री साईनाथदेवताभ्यो नमः। दिव्य अशुभापूजां करिष्ये। ॐ योपा पुष्पमेधः पुष्पवाः प्रजमान् भस्मान् भवति, चन्द्रमावाः पुष्पं पुष्पवाः प्रजमान् भस्मान् भवति, या एवं वेद योपामायतनं वेद आयतनवान् भवति, अग्निर्मायतनं वेद आयतनवान् भवति, या एवं वेद योपामायतनं वेद आयतनवान् भवति। ॐ या एवं वेद योपामायतनं वेद आयतनवान् भवति, अग्निर्वामायतनम् आयतनवान् भवति, यो वृद्धिरायतनं वेद आयतनवान् भवति, आपो वाग्रायतनं वेद आयतनवान् भवति, या एवं वेद योपामायतनं वेद आयतनवान् भवति, वायुर्वामायतनम् आयतनवान् भवति, यो वायुतनं वेद आयतनवान् भवति, आपो वैवायतनं वेद आयतनवान् भवति, या एवं वेद योपामायतनं वेद आयतनवान् भवति, असो वै तत्त्वं वेद आयतनवान् भवति, आमुषत्रं वेद आयतनवान् भवति, आपो वामायतनं वेद आयतनवान् भवति, चन्द्रमा वा आयतनं वेद आयतनवान् वेद आयतनवान् भवति, यच्चन्द्रसं आयतनं वेद आयतनवान् भवति, या एवं वेद योपामायतनं वेद आयतनवान् भवति। ॐ राजाधिराजाय पतये साहिने नमो वै वैष्णवाय कर्मवे तमे काम काम कामं कामेश्वरो वैष्णवो ददातु, कुबेराय वैष्णवराय महाराजाय ते नमः। ॐ तत् ब्रह्म ॐ तत् भाव्यो ॐ तदात्मं ॐ तत् सत्यं ॐ तत् सर्वं ॐ तत् प्रणव। ॐ शान्ति शान्ति शान्तिः। ॐ तद्गत्वेन।